मृत्युममृतं पापदैवं तमेव मृत्युममृतं पापदैवं सर्वात्मनोपेहि जगत्परायणम्। सर्वात्मनोपेहि जगत्परायणम्। यस्मै बलिं विश्वसृजो हरन्ति। यस्मै बलिं विश्वसृजो हरन्ति। गावो यथा वैनसितामयन्त्रिताः। गावो यथा वैनसिगामयन्त्रिताः। यः पञ्चवर्षो जननीं त्वं विहाय। यः पञ्चवर्षो जननीं त्वं विहाय। मातुः सपत्न्या वचसा भिन्नमर्मा। मातुः स्वपत्न्या वचसा भिन्नमर्मा। वनं गतस्तपसा प्रत्यगक्षम्। वनं गतस्तपसा प्रत्यगक्षम्। आराध्य लेभे मूर्तिपदं त्रिलोक्याः। आराध्य लेभे मूर्तिपदं त्रिलोक्याः। तमेन मङ्गात्मनि मुक्तविग्रहे। तमेन मङ्गात्मनि मुक्तविग्रहे। व्यपाश्रितं निर्गुणमेकमक्षरम्। व्यपाश्रितं निर्गुणमेकमक्षरम्। आत्मानमन्विच्छ विमुक्तमात्मदृक्। आत्मानमन्विच्छ विमुक्तमात्मदृक्। यस्मिन्निदं भेदमसत्प्रतीयते। यस्मिन्निदं भेदमसत् प्रतीयते। त्वं प्रत्यगात्मनि तदा भगवत्यनन्ते। त्वं प्रत्यगात्मनि तदा भगवत्यनन्ते। आनन्दमात्र उपपन्नसमस्तशक्तौ। आनन्दमात्र उपपन्नसमस्तशक्तौ। भक्तिं विधाय परमां शनकैरविद्या। भक्तिं विधाय परमां शनकैरविद्या। ग्रन्थिं।